मर्त्यो नरस्मिन् जाग्रतो दूरमुदयति दैवं तदुसुतस्य रथैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो दिग्ने घटवन्ति विदधे खुदीराः पूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्चज्योतिरन्तरवृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविखजपरिगृहीतं तेन सर्वं वा येन धृततायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजो गुङ्खेऽस्मिन् प्रतिशा रतनाः यस्मिच्चिदगुं सर्वभूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारतिर्श्वानिवजन्मनुज्ञाने नीयते वीतुर्वादिनैव ऋतुर्षन्ददनिरञ्जविषं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ओम् शास्त्रशीर्षा पुरुषः शास्त्राक्षः शास्त्रपात सर्वोमिकुं सर्वतस्पृतवाद्यदिश्रामुदं पुरुष एवेदगुं सर्वं जलभूतं च भाव्यं वा उतामृतस्वेतानो जलन्नेनातिरोहति एतावानस्य महिमातो जायाश पुरुषः पादो श्रीस्वाभूतानि कृपास्यामृतं दिवि कृपादूर्ध्व